श्रीगणेशाय नमः। अथ श्रीकृष्णकवचम्। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां। कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां। कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं
कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात्
अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं
सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हिपिच्छलसन्मौलिं शरच्चन्द्रनिभाननां राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हिपिच्छलसन्मौलिं शरच्चन्द्रनिभाननां राजीवलोचनं राजत्
वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ
कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत्
चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतनाहन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं
नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननां राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननां राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः
भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः
ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतनाहन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हैयङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये
श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतनाहन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवा पायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं
सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः
उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हैयङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं
प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं
जपेदेवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे
करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णार्पणमस्तु। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदां कान्तारे पथि दुर्गे च सदा रक्षाकरं नृणां स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलां बर्हि पिच्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिरर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकीसूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां शकटमर्दनः यमलार्जुनहृत्कर्णौ कपोलौ नगमर्दनः दन्तान् गोपालकः पातु जिह्वां हय्यङ्गवीणधृत् ओष्ठं धेनुकजित्पायात् अधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कुक्षौ दन्तिवरान्तकः भुजौ चाणूरहारिर्मे करौ कंसनिषूदनः वक्षौ लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिं द्वारवतीपतिः रुक्मिणीवल्लभः पृष्ठं जघनं शिशुपालः ऊरू पाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणौ यादवः पातु पातु कृष्णोऽखिलं वपुः दिवापायाज्जगन्नाथो रात्रौ नारायणः स्वयं सर्वकालमुपासीनः सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्।
श्रीकृष्णार्पणमस्तु।